छत्रपति संभाजी राजे मई मासस्य चतुर्दशे दिनांके सप्तपञ्चाशतधिक षोडशशततमे वर्षे पुणे नगरस्य समीपे पुरंदर दुर्ग मध्ये जातः अयम् छत्रपति शिवाजी महाराजस्य उत्तराधिकारी तथा च महान पराक्रमी मराठा राजा आसीत्। यदा सः केवलं द्वे वर्षीयः आसीत् तदैव तस्य माता दिवंगता जाता, अतः तस्य पालनं तस्य पितामही जीजाबाई कृतवती। बाल्यकालात् एव सः वीरः साहसी तथा च विद्वान् आसीत्। तस्य भार्यायाः नाम येसुबाई आसीत्। बाल्यकाले सः औरंगजेबस्य कारावासात् तस्य पित्रा सह पलायनं कृतवान् आसीत्। तदा आरभ्य एव सः कठिननिर्णयान् स्वीकर्तुं समर्थः अभवत्। यदा सः केवलं चतुर्दशवर्षीयः आसीत् तदैव सः बुधभूषण नखशिख नायिकाभेदनाम्ना त्रीन् संस्कृतग्रन्थान् लिखितवान्। सः महान् शिवभक्तः अपि आसीत्। यदा शिवाजी महाराजः दिवंगतः जातः तदा मराठा साम्राज्यः संकटे आगतवान्। औरंगजेबः चिन्तयति स्म इदानीं संभाजी शीघ्रमेव परास्तः भविष्यति, किन्तु एवं न अभवत्। संभाजी महाराजस्य रायगढ़े राजतिलकम् अभवत्। मुगलसेना बहुवारं तस्य उपरि आक्रमणं कृतवती। संभाजी महाराजः सर्वदा विजयं प्राप्तवान्। गोवा मध्ये पुर्तगाली सेनया सह तस्य बहुवारं युद्धम् अभवत्। सः स्वजीवने 20+ शतानि युद्धानि कृतवान्, किन्तु एकस्मिन्नपि युद्धे सः पराजयं न प्राप्तवान्। किन्तु एकदा सः गुप्तमार्गेण अल्पसैनिकैः सह यात्रा करोति स्म, तदा तस्य एव परिवारस्य सदस्येन औरंगजेब सेनायाः कृते एषा सूचना दत्ता। एतेन विश्वासघातेन मुगलसेना तेषाम् उपरि आक्रमणं कृतवती। संभाजी महाराजः अल्पसैनिकैः सह मुगलसेनायाः विशालसैनिकैः सह युद्धं कृतवान्, किन्तु अन्ते सः असफलः जातः। औरंगजेबः तं कारावासे स्थापितवान्। औरंगजेबः उक्तवान् यत् अहं संभाजी महाराजस्य कृते क्षमां दास्यामि, किन्तु पूर्वं तेन इस्लाम धर्मं अंगीकरणीयं भविष्यति। किन्तु संभाजी महाराजः तस्य वचनं न अंगीकृतवान्। औरंगजेबः तस्य कृते बहु कष्टं दत्तवान्। मार्चमासस्य एकादशे दिनांके 89+षोडशशततमे वर्षे तस्य शरीरस्य लघु लघु भागाः कृत्वा नद्यां क्षिप्तवान्, किन्तु अन्तिमं श्वासं पर्यन्तं सः हिंदू धर्मं न त्यक्तवान्। तेषाम् एव कारणात् अद्य वयं सुखेन जीवामः। देशे बहुषु स्थानेषु तस्य प्रतिमाः सन्ति। सः अस्माकम् आदर्शः।